ఓం జై శ్రీ మహాగం గణపతియే నమః. ఓం నమో జై శ్రీమన్నారాయణ. ఇవాళ మనము శ్రీ విష్ణు సహస్ర పారాయణంలోని 81 నుండి 85 శ్లోకముల వరకు విని నేర్చుకుందాము. Today we will try to hear the shlokas number 81 till 85 and learn them. తేజో వృషో ద్యుతిధరः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गः सुतन्तु स्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। ఓం నమో జై శ్రీమన్నారాయణ.